श्रीमन्नारायणीयं 96வது दशकम्। त्वं हि ब्रह्मैव साक्षात् परमुरुमहिमन्नक्षराणामकारः तारो मन्त्रेषु राज्ञां मनुरसि मुनिषु ध्वं भृगुर्नारदोऽपि प्रह्लादो दानवानां बहुषु च सुरभिः पक्षिणां वैनतेयः नागानामस्य नन्दः सुरसरितभि च स्रोतसां विश्वमूर्ते ब्रह्मण्यानां बलिस्त्वं क्रतुषु च जपयज्ञोऽसि वीरेषु पार्थः भक्तानामुक्तवस्त्वं बलमसि बलिनां धाम तेजस्विनां त्वं नास्त्यन्तस्त्वद्विभूतेः विकसततिशयं वस्तु सर्वं त्वमेव द्वं जीवस्वं प्रधानं यदिह भवतृते तन्न किञ्चित् प्रपञ्चे धर्मं वर्णाश्रमाणां श्रुतिपदविहितं त्वत्परत्वेन भक्त्या कुर्वन्तोऽन्तर्विरागे विकसति सनकैः सन्ध्यजन्तो लभन्ते श्रद्धास्फूर्तिप्रियत्वात्मकम् अखिलपदार्थेषु भिन्नेष्वभिन्नं निर्मूलं विश्वमूलं परम अहमिति त्वद्विभूतं विशुद्धं ज्ञानं कर्माभिभक्तिः त्रितयमिह भवत्प्रापकं तत्र तावत् निर्विन्नानामशेषे विषय इह भवेत् ज्ञानयोगेऽधिकारः स्कन्धानां कर्मयोगः द्वयिः विनिहितो ये तु नात्यन्तसक्ताः नाप्यत्यन्तं विरक्ताः द्वयि च त्रितरसाः भक्तियोगो ह्यमीषां ज्ञानं द्वद्भक्ततां वा लघुसुकृतवचात्मर्त्यलोके लभन्ते तस्मात् तत्रैव जन्म स्पृहयति भगवन्नागको नारको वा आविष्टं मां तु दैवात् भवजलनिधि बोधायिते मर्त्यदेहे त्वं कृत्वा कर्णधारं गुरुमनुगुणवादायितस्तारयेताः अव्यक्तं मार्गयन्तः श्रुतिभिरभिनयैः केवलं ज्ञानलुब्धाः क्लिश्यन्ते दीवसिद्धिं बहुतरजनुषां मन्द एवाप्नुवन्ति दूरास्तः कर्मयोगोऽपि च परमफलेनन्वयं भक्तियोगः द्वामूलादेव हृद्यः त्वरितमयी भवत्प्रापको वर्धतां मे ज्ञानायैवादियन्तं मुनिरभवत ते ब्रह्मतत्त्वं तु शृण्वन् गाढं त्वत्पादभक्तिं शरणमयति यः तस्य मुक्तिः कराग्रे त्वद्ध्यानेऽपिह तुल्या पुनरसुकरता चित्तसाञ्चल्यहेतोः अभ्यासादाशु शक्यं तदपि वशयितुं त्वत्कृपाचारुदर्भ्यां निर्विन्नः कर्ममार्गे खलु विषमतमे त्वत्कदाथौ च काढं जातश्रद्धोऽपि कामान् अयि पवनपुतेनैव शक्नोमि हातुं तद्भूयो निश्चयेन द्वयि निहितमनाः दोषबुद्ध्या भजंस्तान् पुष्णीयां भक्तिमेव द्वयि हृदयगते मंक्षुनङ्क्ष्यन्ति सङ्गाः
कश्चित् क्लेशार्जितात्तः शयविमलमतिनुत्यमानो जनौगैः प्रागेवं प्राह विप्रः न खलु मम जनः कालकर्मग्रहा वा चेतो मे दुःखहेतुः तदिह गुणगणं भावयत् सर्वकारीति उक्त्वा शान्तो गतस्वां मम च गुरु विभो तादृशीं चित्तशान्तिम् ऐलः प्राकुर्वशीं प्रत्यतिविवशमनाः सेवमानश्चिरं तां गाढं निर्विद्य भूयो युवति सुखमितं शुद्रमे वेति गायन् द्वद्भक्तिं प्राप्य पूर्णः सुखतरमचरत् तत्त्वदुद्धूय सङ्गं भक्तोत्तं संक्रियामां पवनपुरपते हन्त मेरुन्दिरोगान् सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।